ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदय विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। सर्वव्यवहारहेतुर्गुणो बुद्धिर्ज्ञानम् अथवा सर्वव्यवहारहेतुर्ज्ञानं बुद्धिः इत्यपि अस्ति। तत्र बुद्धेर्लक्षणमाह सर्वेति कालादावतिव्याप्तिवारणाय गुण इति। गुणः इति सर्वव्यवहारहेतुत्वम् इत्येतावन्मात्रोक्तौ कार्यसामान्यं प्रति साधारणकारणानि सन्ति खलु कालादीनि तेष्वति व्याप्तिः स्यादतः गुणत्वम् इति। रूपादावतिव्याप्तिवारणाय सर्वव्यवहार इति नाम यत्किञ्चित् व्यवहारहेतुर्गुणः इति यद्युच्यते रूपव्यवहारहेतुः भवति रूपं गुणः। यतः व्यवहारं प्रति व्यवहर्तव्यज्ञानं कारणम् इत्यतः यद्विषयकव्यवहारः तत्र सः विषयः तत्र कारणं भवति। अतः रूपव्यवहारहेतुः गुणः रूपं भवति इत्यतः रूपे अतिव्याप्तिः स्यात् इत्यतः सर्वत्वं नाम सर्वविषयकत्वं व्यवहारे तत्र विशेषणं दत्तं। रूपव्यवहारहेतुत्वं रूपे भवति किन्तु सर्वव्यवहारहेतुत्वं रूपे नास्ति। अत्रापि कथं सर्वव्यवहारहेतुर्गुणो बुद्धिर्ज्ञानं व्यवहारः नाम किं ज्ञानजनकशब्दप्रयोगः। तर्हि ज्ञानजनकशब्दप्रयोगः किं विना न सम्भवति इत्युक्तौ अर्थं बुद्ध्वा शब्दरचना शब्दप्रयोगः खलु। अतः शब्दरचनायाम् अथवा शब्दप्रयोगे अर्थज्ञानं तत्र कारणं भवति। अर्थं बुद्ध्वा इत्यनेन ज्ञात्वा। तर्हि ज्ञानं विना व्यवहारः एव न सम्भवति इत्यतः सर्वव्यवहारहेतुत्वं ज्ञाने सम्भवति। जानामीत्यनुव्यवसायगम्य ज्ञानत्वं लक्षणमित्यर्थः। अन्यदपि लक्षणमुच्यते जानामि घटमहं जानामि। तत्र अनुव्यवसायः नाम किं ज्ञानविषयकं ज्ञानम्। अयं घटः इति व्यवसायात्मकं ज्ञानम्। अयं घटः इत्यहं जानामि अथवा घटमहं जानामि इति ज्ञानं भवति अनुव्यवसायः। यत्र ज्ञानमपि विषयः यस्मिन् ज्ञाने तज्ज्ञानं किं भवति अनुव्यवसायः। तर्हि जानामि इत्यत्र किं ज्ञानाश्रयः अहम् इति तत्र शाब्दबोधः। तर्हि जानामि इति अनुव्यवसाय गम्यत्वं गम्यज्ञानत्वं। जानामि इत्यनुव्यवसाय विषयत्वे सत् ज्ञानत्वं तत् अनुलक्षणं भवति ज्ञानस्य इति अपि उच्यते। बुद्धिं विभजते सयति सा द्विविधा स्मृतिरनुभवश्चेति। संस्कारमात्रजन्यं ज्ञानं स्मृतिः। तत्र स्मृतेर्लक्षणमाह संस्कारेति भावनाख्यसंस्कारः। इदं विपुलतया तत्र न्यायबोधिन्याम् आगतं। भावनाख्यसंस्कारलक्षणं तत्र जलसार्थक्यादिकं तत् अन्यत् किन्तु तथापि अत्र किञ्चित् तदपि स्मर्तुं शक्यते। संस्कारध्वंसे अतिव्याप्तवारणाय ज्ञानमिति नाम संस्कारजन्यत्वं कुत्र भवति ध्वंसं प्रति प्रतियोगिनः कारणत्वम् इत्यतः संस्कारध्वंसे संस्कारः कारणमित्यतः संस्कारजन्यत्वं तत्र संस्कारध्वंसे अस्ति इत्यतः संस्कारध्वंसे अतिव्याप्तिः स्यात् इत्यतः ज्ञानत्वं संस्कारजन्यत्वे सति ज्ञानत्वं। घटादिप्रत्यक्षे अतिव्याप्तिवारणाय संस्कारजन्यमिति ज्ञानत्वमात्रोक्तौ घटादिप्रत्यक्षमपि ज्ञानमेव अतः तत्र संस्कारजन्यत्वं। तर्हि मात्रशब्दः किमर्थं संस्कारजन्यत्वं किमर्थमित्युक्तौ तत्र ज्ञाने प्रत्यक्षादिषु प्रत्यक्षात्मकज्ञाने अतिव्याप्तिवारणाय। मात्रशब्दः किमर्थः इत्युक्तौ प्रत्यभिज्ञायाम् अतिव्याप्तिवारणाय इति। प्रत्यभिज्ञा नाम किं सोऽयं देवदत्तः इति। तर्हि तत्र अयम् इत्यंशे प्रत्यक्षः तदंशे सः स्मृतिः सः अयं नाम तद्देशकालावच्छिन्नः एव अयं देवदत्तः एतद्देशकालावच्छिन्नः इति उच्यते। तर्हि तत्र किमस्ति संस्कारजन्यत्वमस्ति। संस्कारं विना सः इत्यंशः नैव भवति इत्यंशस्य भानं न भवति तत्तांशस्य भानं न भवति। अतः संस्कारजन्यत्वमस्ति प्रत्यभिज्ञापि ज्ञानमेवेत्यतः तत्र ज्ञानत्वमपि अस्ति इत्यतः तत्र संस्कारजन्यत्वे सति ज्ञानत्वमस्ति इत्यतः अतिव्याप्तिः। अतः तद्वारणाय संस्कारमात्रजन्यत्वं नाम संस्कारेतर अजन्यत्वं
संस्कारेतर निरूपित जन्यत्वाभावः इत्यर्थः। तर्हि तत्र संस्कारेतरत प्रत्यक्षम् अयमंशः इदमंशः तावत् प्रत्यक्षेणैव तत्र विषयः भवति इत्यतः संस्कारेतर प्रत्यक्षजन्यत्वं प्रत्यभिज्ञायाम् अस्ति इत्यतः संस्कारेतर अजन्यत्वरूप संस्कारमात्रजन्यत्वं नास्ति इत्यतः प्रत्यभिज्ञायां नातिव्याप्तिः इति। तद्भवति यथार्थो तद्भिन्नं ज्ञानमनुभवः नाम स्मृतिभिन्नं ज्ञानमनुभवः। तर्हि स्मृतिभिन्नत्वे सति ज्ञानत्वम् इत्यर्थः। स्मृतिभिन्नं ज्ञानमनुभवः इत्यर्थः। अनुभवं विभजते सद्विविधः यथार्थो यथार्थश्चेति तद्वदितत्प्रकारकानुभवो यथार्थः। इदानीम् अत्र पश्यन्तु, अत्र कथं स्वीक्रियते तद्वदितत्प्रकारकत्वम् इत्यादिकं यत् किं न्यायबोधिन्याम् उक्तं तत्सर्वम् अग्रे नीलकण्ठ्याम् आगमिष्यति। अत्र अन्या काचित् शङ्का क्रियते। तद्वती इत्युक्तं खलु, तद्वत् नाम किं तन्निष्ठ आधेयतानिरूपित अधिकरणतावत् इत्यर्थः। वस्तुगत्या अस्माभिः प्रकारता इत्यादिकम् उच्यते। तद्वन्निष्ठप्रकारतानिरूपित तन्निष्ठप्रकारतानिरूपकत्वम् इति उच्यते। तर्हि इदानीं तद्वत् इत्यत्र तद्वत्वं नाम किं? तद्वत्वं नाम वह्निमत्वं नाम किं? वह्निनिष्ठाधेयतानिरूपित अधिकरणतामत्वं। तद्वत् तद्वत्वं नाम किं? तन्निष्ठ आधेयतानिरूपित अधिकरणतावत्वं। तच्छब्देन किं स्वीकर्तव्यं? प्रकारीभूतः धर्मः ग्राह्यः। प्रकारः ग्राह्यः खलु। तर्हि इदानीं ज्ञानं किं स्वीक्रियते? घटे घटत्वं। घटे घटत्वम्। इदं ज्ञानं परमात्मकं वा भ्रमात्मकं वा? प्रमात्मकं। किन्तु अत्र प्रकारः कः? घटे घटत्वम्। घटत्वं प्रकारः घटः प्रथमान्ततया यदस्ति तत् प्रकारः भवति वा? अतः विशेष्यं तद्विशेष्यं भवति। यतः प्रथमान्त मुख्यविशेष्यकशाब्दबोधः अङ्गीक्रियते नैयायिकैः, अतः यत् प्रथमान्ततया भवति तद्विशेष्यं। घटत्वं विशेष्यं, घटत्वं विशेष्यं, घटः प्रकारः। अत्र केन सम्बन्धेन तर्हि तत्र विशेष्यप्रकारभावः? घटः घटस्य केन सम्बन्धेन प्रकारता? स्वनिष्ठ अधिकरणतानिरूपित आधेयता सम्बन्धेन प्रकारता। किं? स्वनिष्ठ अधिकरणतानिरूपित आधेयता सम्बन्धेन घटः घटत्वे प्रकारः इति उच्यते। अस्यैव आधेयता सम्बन्धः। स्वनिष्ठाधिकरणतानिरूपित आधेयता इत्यस्यैव आधेयता सम्बन्धः इत्यपि संज्ञा। तर्हि अत्र किमस्ति? घटः केन सम्बन्धेन प्रकारः इत्युक्तौ आधेयता सम्बन्धेन प्रकारः। सम्बन्धाश्च द्विविधाः भवन्ति, वृत्तिनियामकाः वृत्त्यनियामकाः। इदमपि प्राक् कदाचित् उक्तं मया। वृत्तिनियामकाः वृत्त्यनियामकाः इति। वृत्तिनियामकाः नाम वृत्तित्वप्रयोजकाः। वृत्तित्व नाम आधेयत्वप्रयोजकाः सम्बन्धाः। यथा संयोगः। इदानीं संयोगः अत्र इदानीम् अस्मिन् हस्ते उपरि हस्तः अस्ति, अत्र वृत्तिनियामकः। यथा भूतले घटः अस्ति संयोगसम्बन्धेन, सः वृत्तिनियामकः संयोगः। समवायः यथा घटे रूपं समवायसम्बन्धेन वर्तते, नाम यः सम्बन्धः वृत्तित्वं प्रयोजयति सः सम्बन्धः वृत्तिनियामकः इति उच्यते। बहवः सम्बन्धाः वृत्त्यनियामकाः। यथा इदानीम् आधेयत्वम् इत्युक्तम्। आधेयता सम्बन्धेन कुत्रचित् किञ्चित् न भवति, किन्तु सम्बध्यते। सम्बध्यते इत्यस्य भिन्नः अर्थः, वर्तते इत्यस्य अन्यः अर्थः। वर्तते नाम वस्तुगत्या वर्तते। वस्तुगत्या यथा अस्मिन् हस्ते इयं दूरवाणी वर्तते, अयं वृत्तिनियामकः संयोगः। एवं स्थापयामि चेत् अयं वृत्तिनियामको भवति वा? एवं न भवति। एवं भवति चेत् न तिष्ठति खलु। तर्हि अयं सम्बन्धः वृत्त्यनियामकः। तथापि सम्बन्धः अस्ति, तर्हि आधेयत्वमपि तादृशः एव सम्बन्धः। इदानीम् आशङ्का किमित्युक्तौ तद्वन्निष्ठविशेष्यता इत्युक्तं खलु। तद्वत्वं नाम किं? तन्निष्ठाधेयतानिरूपित अधिकरणता इत्यर्थः। तर्हि तच्छब्देन किं स्वीकर्तव्यं? प्रकारः ग्राह्यः। प्रकृते प्रकारः कः? घटे घटत्वम् इत्यत्र घटः प्रकारः। घटस्य
केन सम्बन्धेन प्रकारत्वम् इत्युक्तौ आधेयता सम्बन्धेन प्रकारत्वं तर्हि आधेयता सम्बन्धेन घटनिष्ठ प्रकारता घटनिष्ठ आधेयता इत्येव न सम्भवति यतः तस्य वृत्त्यनियामकत्वात् वृत्तित्वं नाम आधेयत्वं तर्हि वृत्तितावच्छेदकः सम्बन्धः वृत्तिनियामकः एव स्यात् यथा संयोगः समवायः स्यात् किन्तु आधेयता सम्बन्धस्तु वृत्तिनियामकः अतः घटरूप प्रकारनिष्ठ आधेयता सम्बन्धावच्छिन्न आधेयता इत्येव न सम्भवति अतः आधेयता सम्बन्धेन घटवत्वम् अत्र कथं वक्तव्यम् आधेयता सम्बन्धेन घटवन्निष्ठ विशेष्यता निरूपित घटनिष्ठ प्रकारता निरूपकत्वात् इदं ज्ञानं प्रमात्मकम् इति वक्तव्यम् किन्तु आधेयता सम्बन्धेन घटवत् घटत्वं न भवति घटवत् घटत्वं न भवति तर्हि तद्वन्निष्ठ विशेष्यता निरूपकत्वम् इत्येव नास्ति इत्यतः घटे घटत्वम् इति प्रमायां तद्वन्निष्ठ विशेष्यता निरूपित तन्निष्ठ प्रकारता निरूपकत्वे सति ज्ञानत्वम् इति लक्षणस्य अव्याप्तिः इति आशंका घटे घटत्वं ननु घटे घटत्वम् इति प्रमायाम् अव्याप्तिः घटत्वे घटाभावात् घटत्वे घट अभावात् घटत्वे घटः नास्ति न वर्तते किन्तु संबध्यते यथा घटे घटत्वं वर्तते तद्वत् घटत्वे घटः न वर्तते तद्वत् घटत्वे घटः न वर्तते रूपे घटः वर्तते वा घटे रूपं वर्तते वा घटे रूपं वर्तते घटे रूपं वर्तते न तु रूपे घटः किन्तु रूपेण सह घटस्य सम्बन्धोऽस्ति वा न वा अस्ति सम्बन्धः तथा च प्रकृते किं स्वीक्रियते वास्तविकसम्बन्धमादाय वृत्तिनियामकत्वं नास्ति खलु आधेयत्वस्य तर्हि तद्वत्वम् इति घटवत्वं घटत्वे न सम्भवति आधेयता सम्बन्धेन इति अव्याप्तिः इति आशंका घटत्वे घटाभावादिति चेन्न यत्र यत् सम्बन्धोऽस्ति तत्र तत् सम्बन्धानुभवः इत्यर्थात् तर्हि तद्वत्वम् इत्यस्य न तु वस्तुगत्या विद्यमानत्वम् इत्यर्थः अपि तु तत्सम्बद्धत्वम् तत्सम्बद्धनिष्ठ विशेष्यता निरूपित तन्निष्ठ प्रकारता निरूपकत्वम् इत्यर्थः तत्सम्बद्धत्वम् इत्यर्थः तर्हि प्रकृते आधेयता सम्बन्धेन घट सम्बद्धत्वं घटेन सह वर्तते नाम यत्र वस्तुगत्या येन सम्बन्धेन यः सम्बद्धः भवति तत्र तस्य प्रकारता अवगाहि ज्ञानम् यत्र नाम घटत्वे घटः येन सम्बन्धेन वस्तुगत्या सम्बद्धः अस्ति स्वनिष्ठ अधिकरणता निरूपित आधेय सम्बन्धेन सम्बद्धः अस्ति घटः इत्यतः तत्र नाम घटत्वे घटस्य प्रकारता निरूपकावगाहि ज्ञानं यदस्ति घटे घटत्वमित्याकारकं ज्ञानं तत् प्रमात्मकम् इत्यर्थः अतः तद्वन्निष्ठ विशेष्यता निरूपितत्वम् इत्यस्य तन्निष्ठ आधेयता निरूपित अधिकरणतावन्निष्ठ विशेष्यता निरूपकत्वम् इति नार्थः अपितु तद्वन्निष्ठ नाम तत्सम्बद्धनिष्ठ विशेष्यता निरूपितत्वम् इत्येव अर्थः एवञ्च घटवत्वं यद्यपि घटत्वे नास्ति किन्तु घटसम्बद्धत्वं घटत्वे अस्ति अतः उच्यते किं यत्र यत्सम्बन्धोऽस्ति यत्र नाम घटत्वे घटसम्बन्धोऽस्ति तत्र घटत्वे तत्सम्बन्धानुभवः तस्य तत्सम्बन्धानुभवः तेन सह यः सम्बन्धः घटेन सह यः सम्बन्धः तदवगाहि यद् यः अनुभवः सः प्रमा इत्यर्थः तथा च घटत्वे घटसम्बन्धोऽस्ति यद्यपि घटत्वे घटः नास्ति नाम न वर्तते तथापि घटत्वे घटसम्बन्धोऽस्ति इत्यतः नाव्याप्तिः सैव प्रमेत्युच्यते यथार्थानुभवः एव शास्त्रे प्रमा इत्युच्यते यथार्थानुभवस्यैव प्रमा इत्यपि संज्ञा तदभाववत् तत्प्रकारकाश्च अयथार्थः अयथार्थानुभवन् निरूपयति तदभाववतीति भवतु अत्र अनन्तरं भवतु इदानीम् अत्र यत् घटे घटत्वम् इत्यत्र
वृत्त्यनियामकसम्बन्धेन सम्बद्धत्वं भिन्नं वृत्तिनियामकसम्बन्धेन वर्तमानत्वं भिन्नम् इत्यस्मिन् अंशे किञ्चित् चिन्तनम् अधिकं कुर्वन्तु। तथा शीघ्रं नैव अवगम्यते।